परिसरः प्रस्तौति नाटकं वीरांगना हीरादे। देवाणाधिपतिर्बभूव विदितो राणाप्रतापो महान् कुम्भागौर्हमीरसूरजमला सांगा च देशप्रिया पृथ्वीराजनिभायुधाश्च समरे सम्भाषिता जीवता एते राष्ट्रहिते वसवपुषो वन्द्या सदा सादरम्। स्वागतम् स्वागतम् स्वागतम्। अत्र भवतां समेषां नाट्यरसिकानां केन्द्रीय संस्कृत विश्वविद्यालयेन आयोजिते अखिल भारतीय रूपक महोत्सवे राकेश कुमार जैन दीपक भारद्वाजाभ्यां रचितम् एकं नूतनं रूपकं वीरांगना इति एतस्यैव अभिनव रूपकस्य मंचनेन भवतां मनोरंजनाय बद्ध परिग्रह वयं कुशीलवाः। अम्ब अंधकारः अंधकारः तूष्णीं भव। प्रतिवारं मया बोधितं यदन्धकारात् मा भयसि। त्वं वीरः खलु न वा? अरे किं श्रूयते? पश्यामि। अहो गृहस्वामिनी ममैषा या अंधकारभीतस्य मम पुत्रस्य उत्साहं वर्धयति। सत्यमेव अस्ति, वीरमातुः वीर एव उत्पद्यते। राजपुत्राणां वीरकथाभियुक्ते इतिहासे अत्रत्याः वीरमहिलाः उपेक्षितुं न शक्यन्ते। आर्ये इहागच्छ। यमस्मि आर्यपुत्र। इलानदेणी आपणी हाल रियो हुलराय पूत सिखावे पालने मरण बढ़ाई माय। प्रिये साधु गीतम् एतदेव भारतीय महिलानां चरित्रं। स्वस्य पितरं प्रियं भर्तारं श्रुतं च रणक्षेत्रे इदं मुक्त्वा सप्रसादं प्रेषयन्ति प्राणः गच्छेयुः, किन्तु गात्रैः वा रणक्षेत्रात् कदापि न पलायितव्यं। यान्ति चेत् यान्तु प्राणः, जन्मभूमेः रक्षा नित्यं कर्म। आर्य यदि कश्चित् स्वपतिरपि भयेन लोभेन वा मातृभूम्याः विश्वासघातं कृतवान् कातरतां वा दर्शितवान् तदा तस्य दीर्घायुष्यं कामयमानापि स्त्रिया स्वयं रणचण्डिकाया रूपं धृत्वा तं दण्डितवत्या। अस्माकं वीराङ्गना कातरस्य पत्नी इत्यपेक्षया वीरस्य विधवा इति व्यपदेशे गौरवम् अनुभवन्ति। स्वामिन् सहसा युद्धदुन्दुभि कथं मन्यते? अहो यस्य भयमासीत् तदेव अभूत्। अल्लावदीन खिलजी अनुरक्तां ससुतां फिरोजाम् अस्वीकुर्वतः वीरं देवस्य जालोर नगरं परितः सेनयाः विनोत्। अहो यदि एवम् अस्ति चेत् तन् महत् विचित्रम्। सत्यमेव अद्य यावत् एते मलेच्छाः केवल क्षत्रिय कन्याभिः एव बलादपहरणार्थम् आक्रमणं चक्रुः, किन्तु प्रथमवारम् एते क्षत्रिय राजकुमारेण सह स्वकन्यायाः विवाहं कारयितुम् आक्रमणं चक्रुः। तदेहि मातृभूमिं रक्षितुम् आवामपि समरभूमिम् अवतरावः। शृणुता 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 महाराज कान्नड़ देवस्य आज्ञा सर्वे विशिष्टाः जनाः नागरिकाश्च सूच्यन्ते यत् जालोर नगरम् अल्लावदीन खिलजी आक्रान्तवान्। निशीथे दुर्गस्य सर्वाणि द्वाराणि पिहितानि भविष्यन्ते। सर्वे स्वक्षेत्रेभ्यः धान्यं पशून् च आनयन्तु। रात्रावेव सर्वे
सप्ताह क्रियन्ता यः खलु राजाज्ञा उल्लङ्घिष्यते स दण्डयिष्यते। अरे चंपा फुलवा उतावळ कर जल्दी अरे सुगुणा अरे फुलवा में चालू अरे चंपा अरे मेरा जनावर भूखा मर जैसे मैं चालू अरे अरे नहीं मैं चालू हूँ क्या तू मेरी घास से आड़ी है गाय की गाय मैं मान रही है बहुत आगे खिलजी ने सियाड़ा रो विनाश कर भी राक्षस रो मन नहीं भरे जो अठे भी आपू गयो हाले अंतर हम असली राधे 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 समझ राधे बच राधे जिनावर हो नावर देख अरे राधे राधे देख रो अरे राधे समझ सखी राधे सखी तार में तो घणी ताकत है सखी सर्वत्र बलिरेव न सिद्ध्यते कार्यम कदाचित बुद्धिरूपी आवश्यकता भवति हले न श्रुतं वा बुद्धिर्यस्य बलं तस्य पहले देख तो मैं डर गई राधे उन्हें देख रही आला क्यों वो तो स्टलादी घटे भी आप हो क्यों सखी तस्य वृषभस्य साम्यं तेन लवदिनेन मा कुरु तस्य अपेक्षया अयं श्रेष्ठः एव प्रकृत्या दुष्ट एव असौ जातुचित् अधुना आगतश्चेत् जालौर्वीराणां खड्गतेक्ष्ण्यम् अनुभूय एव मरिष्यति यास्यति वा ल्यो सुगुणा एनरो उत्साह तो देख आहे राधे बचपन सुई ऐसी है इनरो बस चाले तो अभी रणभूमि में तलवार ले कूद पड़े अथा किम मातृभूमि रक्षणार्थम साक्षात यमराजेन सापि योद्धमुत्साही कोण मराठा खिलजी सखी अद्य सुगुणा खिन्न प्रतीयति सखी किम जातम आली चिंतारी तो बात ही है मारा स्वामी भी युद्ध मचा देना युद्धरा नाम सुनते ही मारो हिबड़ो कांपे मन तो करे कि परिवार ने देर कठे और चली जाऊं मारो डर भी वही है सुनिया दुश्मन रे फौज 10 गुना है वो खिलजी बड़ो दुष्ट है ताबरारी बड़ा बढेरारी हत्या कर देवे मैं तो खुद घना दिना पहले अठल सुझाव चावे पर मेरा भरतार ही नहीं माना उन्नति खलु युवा कदाचित इतः पलाय गमिष्यतः चेत् कुत्र गमिष्यतः एषः नरपिशाच खिलजी तत्रापि आगमिष्यति तदा युवयोः कायरोपति अपकीर्तिं प्राप्स्यतः युद्धक्षेत्रात् पलायितः क्षत्रिय कस्य विश्वासभाग भवति अरे ही राधे काई तने डर नहीं लागे सच्ची बोल सखी काई तने डर नहीं लागे या बस मां के आगे बड़ी-बड़ी बातें कर रही है भयम कस्य भयम कस्मात् भयम ओही भयम आपने भरतार ने वीर गति में भेजा पश्य सखी कस्यचित् वीरस्य विधवा इति व्यपदेशः श्रेष्ठः न तु कायरस्य सधवा इति हे राम जी कितनी आसानी से विधवा हो बारी बात कर रही है तने पता है मेरा नानो सा सियाड़ा माया और बेटे भाई जी ने वीर गति मिली और लाज बचावा खातिर भाभी साने जोर करना पड़ा सखी जोहर कृत्यम कुर्वन्तीनां सतीनां तेजसा समक्षम अग्नेरपि तेजो मंदायते कालोऽयं न शिथिलितायाः स्मरत सख्यः स्वभर्तॄणां वयमेव सम्बलानि प्रेम्णा सम्मानेन च तान् युद्धाय प्रेक्षिष्यामो वयं स्मरत मातृभूमेः धर्मस्य वा रक्षणदायित्वं न केवलं पुरुषाणामेव अपितु क्षत्रिय नारीणामपि तू साची कह रहे है सखी अब मारो डर भी नहीं रही हो देश की रक्षा अब मैं भी करशा अस्तु तर्हि वरया दुर्गं गच्छामः नो चेत् स्वस्वामिभ्यः प्राक् खिलजी सेनया अस्माभिरेव योद्धव्यं स्यात् तदपि अनेन दात्रेण मुख्यं तु
किन्तु अपहृतधनं प्रागेव लब्धम्। भोः पश्यतां पुनरपि बोधये गच्छतामितः नो चेत् नो चेत् किं करिष्यसि सुन्दरी? अहं तु वदामि कलशमेक तत्र प्रक्षेप्य आगच्छ मया सह। पश्यतु भवतीनां नृपस्तु द्वित्रेषु दिनेषु मरिष्यति। यस्याः प्रजायाः नृप एव न स्यात् तस्याः का गतिः? अतः ब्रवीमि यत् मरणात् वरमस्ति मया सह प्रणय सम्बन्धः। आगच्छ। या अल्लाह! अरे दुष्ट दूरते भाईजान आवाम देवालयस्य यत् कोऽपि वादयित्वा पलायति। दुष्टे इदानीं कुत्र गमिष्यसि? भाव या अल्लाह! अस्ति ते गतिः वयं न अबला अपि तु प्रजा। या अल्लाह! मित्र जलाल मारं पृष्ठं मारक्तं कृतवत्या धूर्त स्त्रिया तव का स्थिति लब्धं तया प्रतदलम्। अहोरे बिलाल मियां किञ्चिदधिकमेव लब्धम्। मम तु हस्तमेव सम्यक्तया न प्रसरति। या अल्लाह मियां कीदृशः दुराग्रहः सुल्ताने सञ्जातः। यमुनायाः तीरे सुखेन निवासः आसीत्। एषा अत्र मरुस्थले आनीतवान्। अस्य दुराग्रहस्य कारणं न जानासि खलु? पश्य अद्भुतोऽयं प्रासादः। देहली सुल्तानस्य एतादृशं वैभवं दर्शनीयम्। एतत् वैभवं तु देवानामपि दुर्लभम्। एका किं वयमत्र दासात् प्रशंसनार्थम् आगता होता स्वामिनः सम्मान संरक्षणार्थम्। अहं तु केवलं सत्यमेव वदामि। यस्य सुल्तानस्य एतादृशं वैभवं येन सह युद्धे कः विवेकः? किं युवराज? राजपुत्राणां खड्गः न केवलं विवेकेन जायते अपि तु स्वाभिमानेनापि। स्वाभिमानः स्वाभिमानः तावदेव शोभते यावत् शिरः अन्धरायां नग्नः। अहं तु ब्रवीमि यत् सुल्तानेन सन्धिरेव राष्ट्रहिताय वरम्। एतस्मात् श्रः कर्तनमेव वरम्। तात चौहान वंश समुत्पन्ना वीरसुपुत्रः वयम्। किमस्मादृशानां शूराणामपि एतादृशी स्थितिः आपतितः श्रीगलत् गजेन्द्राः पलायिष्यन्ते। अहो वीरं देव
तथापि कथमस्मिन् भवति तव अनुरागः? यदि अयं न लभ्येत तदायं मारणात् भविष्यति मारः। दिल्ली सल्तनत के बादशाह सुल्तान अलाउद्दीन खिलजी तशरीफ ला रहे हैं। का ते चिंता अस्ति ते पिता समग्रस्य हिंदुस्तानस्य प्रभुः न ते भविष्यति किमपि दुर्लभम्। सुल्तान चालो राजकुमारं परिणेतुम् इच्छति। विरमदेव असि त्वं निर्लोमकायः ईश्वरस्य लोमदानकाले त्वं कुत्र आसि? सुल्तान तदा बुद्धिं ग्रहीतुम् अगमम्। ततः परं यदा लोमानि ग्रहीतुं गतः तदा ज्ञातः मम भागानि लोमान् तु सुल्तान गृहीतवान्। तर्हि अहं भवतः भागं बुद्धिं ग्रहीतवान्। बोस! विरमदेव चञ्चल नयने धन्यमदीये गते चञ्चल नयने धन्यमदीये गते मध्ये सभं त्वां दर्शं दर्शं मध्ये सभं त्वां दर्शं दर्शं कमपि हर्षमिते नयने चञ्चल नयने धन्यमदीये गते चञ्चल नयने धन्यमदीये गते अवशं मनो मे धावति कथमिह अवशं मनो मे धावति कथमिह वारं वारं स्फुरति कथमिह त्वद्वपुरम्यं ध्यायं ध्यायं मनो न शममयते नयने चञ्चल नयने धन्यमदीये गते चञ्चल नयने चञ्चल नयने चञ्चल नयने धन्यमदीये गते विरमदेव राजपुत्रेण सह यवनकन्यया परिणय अनुचितोऽयं
एवं न संभवति कदाचित् वीरं देव हिंद सुल्तानस्य प्राणप्रियायाः पुत्र्याः स्वामित्वं त्यक्त्वा नरकं जिगमीषसि तर्हि भोक्ष्यसे ममापमानस्य फलम् अचिरादेव। अल्लावदीनस्य पुत्र्याः फिरोजायाः युवराज वीरं देवेन सह परिणयस्य प्रस्तावः प्राप्तः। अहमत्र अन्तिम निर्णयात् प्राक् भवतां सर्वेषाम् अभिमतं ज्ञातुमेहे। अत्र विचारस्य अवसरः एव नास्ति। प्रस्तावोऽयं वीरं देवस्य परिणयस्य यदि तस्मै न रोचते तर्हि प्रस्तावः एव नास्ति। सम्यक् उक्तं भवता। क्षत्रियभूषण स्वरूप अस्माकं चौहान वंश च तस्य नराधमस्य म्लेच्छकुलः। अत्र कदाचित् अल्लावदीनः कुपितो भवति चेत् भवतु नाम अस्माकं खड्गभल्लानां प्रहारधारा तस्य कोपाग्निं शमयितुं समर्था ननु। पीका मम अभिमतं वर्तते। उत्तरं वदतु। एवमस्तु तथैव वदतु। मम अभिमतं वर्तते यत् विषयस्मिन् पुनरपि गहनतया विचारः स्यात्। न केवलं भावुकहृदयेन अपि तु देशिताय बुद्ध्या निर्णेतव्यम्। बन्धो कथय किं ते अभिमतं? तस्य यवनाधिपस्य अनुरक्तिः कामदृष्टिर्वा प्रायः राजकन्यासु एव भवति। हि अमेव तस्य नराधमस्य दुष्प्रकृतिः हिंदू नारीणां बलात् शीलभङ्गाय सदा प्रयतते। नायमत्र विषयः। पीका मा शब्दक्रीडां कुरु। यद् वक्तव्यं तद् वदतु भो। मम अभिप्रायः स्पष्ट एव। तस्य यवनाधिपस्य पुत्रीमोहः अस्माकं बलं भविष्यति। पुत्र्याः वसुरालयं जालौरं प्रति स कदापि आक्रमणं न करिष्यति। तथा च अल्लावदीने अनुकूले सति अन्येऽपि राजानः स्वप्नेऽपि अस्माकं विरोधं न करिष्यन्ति। हस्तद्वयमोदकम्। उच्चमरेच्छात् अल्लावदीनात् भीत्वा किं वयं चौहान वंशजाधुना स्त्रीणाम् अवलम्बनं करिष्यामः तर्हि देहस्मान्। क्षम्यतां लज्जितं ममाभिप्रायः नासीत्, परन्तु पुनरपि कथयामि। मामो लाजे भाटिया कुल लाजे चौहान जे मैं परलू तुरकनी पश्चिम मुगे भाण युवराज वीरम देव विजेता। पीका यदि तव कथनानुसारेण कदाचित् तां फिरोजां पुत्रवधू रूपेण स्वीकुर्मश्चेत् तथापि सः भावशून्यः पाषाणहृदयः यवनाधिपः सर्वदा अस्माकम् अनुकूलः भविष्यति इत्यत्र संशयः एव। अत्र एका कूटनीतिः। कूटनीतिः? आम्, कूटनीतिः। विवाहानन्तरं युवराजः तस्याः अंशः मा भवतु। विरोधे प्रदर्शिते सति कष्टान्येव सोढव्यानि इति भयं प्रदर्श्य रक्तपातेन विनैव यवनाधिपः अस्माकं वशीभूतो भविष्यति। जीर्णोपानति वा कस्मिंश्चित् कोणे सा
फिरोजा तिष्ठेत् विगतय्या फिरोजा यदि त्वं युद्धात् अनुभव से भीतिं तर्हि त्यक्त्वा कृपाणं पलायस्व सत्वरं न चालोर्भूमौ गात्राणाम् आवश्यकता वीरं देवा विगतय्या वीरं देवा विगतय्या राजप्रासादे एतत् किं प्रचलति अप्सरतमितः कंकणानि धारक कातर विगतय्या कातर कातर कातरः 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 कथं मां वारं वारं कातर इति वदति बाढम् आजीवनं येन निश्चल भावेन राष्ट्रसेवा विहिता तस्मै तस्मै कातर इति उपाधिरेव दत्तः युवराज टीका युद्धे आसन्ने न युक्तः स्वपक्षे तर्हि बोधयन्तु रूपयौवन गर्वितं स्वपुत्रं कथनीयं कथितं मया गच्छामि सम्प्रति परम् अपनामेतत् न कदापि विस्मरिष्यामि न कदापि विस्मरिष्यामि न कदापि विस्मरिष्यामि षण्मासाः व्यतीतास्माकं सम्प्रति वयमधिकं न स्थातुं शक्नुमः एतादृक्षुलगेषु दुर्गेषु वयं यदि एतावन्तं कालं व्यर्थं कुर्मः चेत् अस्माकं हिन्दविजयलक्ष्यस्य किं भविष्यति सुल्तान अस्माभिश्चिन्तितं यत् दुर्गे मित्रान्मासानवरोधो भविष्यति चेत् बुभुक्षया पिपासया कान्हड़देवा भवतां चरणेषु निपतिष्यति। दुर्गे अनवरतं शतग्निप्रहारो भवति सुल्तान, परन्तु इदानीं यावत् दुर्गान्तर्गमनार्थं मार्गः न लब्धः, अपि तु शतग्निप्रहारेण अस्माकं शतग्निः विनिष्टा। अहम् एतत् सर्वं श्रोतुं भवन्तौ योद्धस्वामिनौ न नियोजितवान्। एते सौनकराज चौहानः प्रथमं तु सोमनाथस्य निधिम् अस्माकं सेनाः हतवन्तः, यस्य प्रतिशोधः शिवानाथदुर्गे नष्टे सति पूर्णः। एते दुर्भाग्यवन्तः दुष्टाः मम पुत्र्याः सह विवाह प्रस्तावमपि स्वीकृतवन्तः। अधुना एतां तादृशीम् अवस्थां प्रापयामि समग्रे हिन्ददेशे कोऽपि अलावदीनस्य अवहेलनां न कर्तुं शक्यते। सुल्तान भवतां सम्माने योऽपि आक्षिपति तस्य केवलं मृत्युरेव दण्डः। केवलमेकवारं दुर्गप्रवेशस्य अवसरः प्राप्येत एषैव प्रयासः। यतस्मत् सेना एकदा दुर्गं मध्ये प्रविशेत् तदा तु वयं ताण्डवं करिष्यामः। कीदृशः नपुंसकः मत्पार्श्वे आपतितः। युवयोः पार्श्वे 7 दिनानि सन्ति 7। यदि युवां किमपि न कर्तुं शक्नुतां चेत् अहं युवयोः शिरच्छेदनं करिष्ये। एकः राजपुत्रः प्रमुखः आगतः, वदति यत् केवलं भवता एव वार्ता करिष्यति एकान्ते। किमिदं षड्यन्त्रं तु नास्ति सुल्तान।
यद्याज्ञापयति देवः तदा बन्दीकृत्य प्रस्तोष्यामि। मन्मनोऽपि एतदेव चिन्तयति। गच्छत तमाने। अभिवन्दनं सुल्तान। आगच्छत प्रमुख। कथम् आगतोऽसि शत्रुपक्षे? कन्नडदेव पक्षात् सन्धिप्रस्तावमानय किम्? नैव सुल्तान, अहं स्वस्य विश्वासपात्रतायाः प्रमाणमानीतव भवतां सेवायां। विश्वासपात्रता संदिग्धता च उभयोः साहित्यं न भवति प्रमुख। आवरणमुद्घाट्य नाम वद। अहं जालौरस्य सामन्तः पीकादह्यास्मि, परन्तु अद्यारभ्य मम विश्वासपात्रता भवतां कृते वास्ति। अस्य विश्वासपात्रतायाः किं मूल्यं भवेत्? तदस्य च किं प्रमाणं दास्यसि? मम मूल्यं जालौराधिपतित्वं। भवते दुर्गप्रवेशाय मार्गं दास्यामि। निरंजन, अलग निरंजन, ते अस्माकं गुरुवर्य साक्षात् नीलनेत्र महाराज। नीलनेत्र महाराज की ते महन्ता सिद्ध सांप्रतं मौनमनुपालयन्ति। नीलनेत्र महाराज की जय हो। नीलनेत्र महाराज की जय हो। यापि किमपि समस्या अस्ति चेत् आगत्य पृच्छतु। महाराज महाराज मम एका समस्या। महाराज महाराज मम एका समस्या। अप्सरा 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 इदानीं तु महिलानां क्रमः। महाराज महाराज भवत्याः का समस्या? सासू माँ ओ महाराज सासु माँ। नीलनेत्र महाराज की जय हो। ममापि एका समस्या। कृष्ण संस्कृतम् इदानीं तु महिलानां क्रमः। जय हो नीलनेत्र महाराज की जय हो। कथय वत्स। क्या हुआ? वाह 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 वाह। क्या हुआ? वाह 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 वाह। मेरी बकरी का बच्चा वही मिला जहाँ महाराज ने बताया था। जय हो नीलनेत्र महाराज की जय हो। अरे महाराज बिना बोले ही इतना कुछ कर देते हैं। महाराज जब बोलेंगे तो क्या करेंगे? महाराज महाराज अब कब बोलोगे? महाराज बोलो महाराज, बोलो। बोलो। हिरादे चल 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 चल। तुम्हें पता है हिमालय से बहुत महान महाराज आए हैं। सबकी समस्या दूर कर रहे हैं। एक की तो बकरी को बच्चा ढूंढ दिया और आस्ते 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 चला शीघ्र चला। भगवान प्रणाम। आयुष्मती भव।
अलग निरंजन वयं द्विवारं कुत्रापि न गच्छामः। नीलनेत्र महाराज की जय हो। प्रति कुत्रापि तीक्ष्ण वस्तूनां समीपे गत्वा एव गुरुवर्यः मौनभङ्गं करिष्यन्ति। नीलनेत्र महाराज की जय हो। नीलनेत्र महाराज की जय हो। महात्मन् मम पार्श्वे दात्रम् अस्ति एव वदन्तु गुरुवर्याः। न केवलं दात्रमेकं पर्याप्तम् अपि तु अपरिमितानां तीक्ष्णवस्तूनां भाण्डागारः अपेक्षितः यथा शस्त्रागारः। महाराज शस्त्रागार हाँ। भोः महात्मन् तव गुरोः नेत्रे कथं नीलता? अलग निरंजन गुरुवर्याः साक्षात् महान्तः सिद्धाः सन्ति। संसारस्य पापानि दर्शनमात्रेणैव हरन्ति। सर्वाणि पापानि सङ्गीभूय एतेषां नेत्रस्य नीलवर्णं शोभन्ते। अतः यथा नीलकण्ठः शिवः तथैव अस्माकं गुरुवर्यः साक्षात् नीलनेत्रः। नीलनेत्र महाराज की जय हो। नीलनेत्र महाराज की जय हो। या अल्लाह, क्या अल्लाह पकड़े गए। घृण्यन्तु सत्वरं ते शत्रोः गुप्तचरौ। हे दुष्टे साम्प्रतं त्वं रक्षिता नो चेत् अद्य त्वमपि शिक्षिता भविष्य। न बिभेमि युष्मदृशेभ्यः। अहं वीर सामन्तस्य धर्मपत्नी। वीर सामंत तब सा सामंत पतिस्तु सुल्तान श्याम के उपविष्टा पत्नी च राष्ट्रभक्ति प्रदर्शयति। अस्मान् भ्रमयितुमेव मम स्वामिनी मिथ्याम् आरोपयत। षड्यन्त्रमिदं सत्वरम् असफलं भविष्यति। भजन जानासि विश्वासघातिनः पत्नी अपि विश्वासघातिनी। अहं सत्यं वदामि इयं हीरादे विश्वासघातिनी स्वराष्ट्रद्रोहिणः पत्नी। राष्ट्रद्रोहिणः पत्नी अपि राष्ट्रद्रोहिणी। राष्ट्रद्रोहिणी भगवन् करोमि किमहम्। भगवन् करोमि किमहम्। भगवन् करोमि किमहम्। सिन्दूरो मम इतः राजते जनन भूमिरिह मम विराजते। संशयेऽस्मि पतिताहं। संशयेऽस्मि पतिताहं। भगवन् करोमि किमहम्। भगवन् करोमि किमहम्। भगवन् करोमि किमहम्। भगवन् करोमि किमहम्। जनन भूमिरिति
जनन भूमिरिति स्वान्तवचः अवधेयम् जनन भूमिरिति स्वान्तवचः करोमि तदहम् स्वामिन् गृहाण एतत् सुरक्षितं स्थापय। अद्य विलम्बः कथं सञ्जातः? कस्याञ्चन महत्त्वपूर्णायां योजनायां कार्यं कुर्वन्ति स्म। आम्, योजना तु महत्त्वपूर्णैव अस्ति। अनया अस्माकं जीवनं परिवर्तिष्यते। भवान् मद्यपानं कृतवान्, जालूरि युद्धसङ्कटम् अस्ति, भवान् एवं करोति। भाविनौ विजयस्य प्रसन्नतायां किञ्चित् स्वीकृतं मया। किम् अल्लावदीनेन साकं सन्धिकार्यं विहितं? पुनः कूटनीकार्यं किमस्ति? अरे, तेन सह युद्धे अस्माकं को लाभः? तस्य आक्रमणेन अस्माकं भाग्यं फलिष्यति। प्रिये, जानीहि, अधुना कष्टं समाप्तमेवेति। तव स्वामी अचिरादेव जालौरस्य अधिपतिः भविष्यति। एषः कीदृशः नगरप्रलापः? अहं भवतः एतादृशं व्यवहारं पूर्वं कदापि न दृष्टवती। भवतः मनसि किं प्रचलति? कुतः एषा अनिता? अये मम मुग्धे, भीतेर आवश्यकता नास्ति। कन्नडदेवस्य सेवायां बहूनि वर्षाणि व्यतीतानि। किं लब्धं तस्मात्? केवलं तस्य पताकाम् उत्थाप्य युद्धं करणीयम्। समाप्ते प्रथमे अपरः आरभ्यते। मया सन्देह प्रार्थितं, किन्तु वीरं देवः यस्य वयसोऽधिकानि युद्धानि मया कृतानि स मां कातुरम् अवदीत्। माम् उक्तवान् यत् भयमस्ति चेत् दुर्गं परित्यज्य गच्छ। भयं सोऽपि मयि। अस्माकम् अन्नदाता महाराजमयी अनुजायामेव स्निह्यति। भवन्तः महाराज कान्नडदेवः तु अद्यतनः महाराजस्ते। स्वारभ्य अहं भवितास्मि। जालौर् नरेशः सर्वत्र ममैव जयघोषो भविष्यति। महाराज बीका विजयताम्। भवतः वचसि द्रोहस्य दुर्गन्धः वर्तते। अद्य भवद्भिः स्वकुलं कलङ्कितम्। कलङ्कः नास्ति। अयं तु गौरवस्य विषयः। अरे भवान् यत् दासत्वम् अनुभवति तत् क्षत्रियधर्मः अस्ति। विरोधे मर्यादायां भव। मां धर्मं न शिक्षय। एषा राजनीतिः। अत्र कोऽपि स्वकीयः परकीयो वा न भवति। साम दाम दण्डभेदैः राजग्रहणमेव क्षत्रियधर्मः। भवन्तं धनस्य राज्यस्य च लोभे क्षत्रियोचित धर्ममपि विस्मृतवान्। स्मारयामि, स्मरतु तवां धर्मस्य रक्षायै प्राणत्यागं क्षत्रियधर्मः। मातृभूम्यै प्राप्ता वीरगतिः क्षत्रियधर्मः। सखड्गेन स्वामी भक्त
प्रतिज्ञाया निर्वाह क्षत्रिय धर्म निश्चलं सवीर्यं लक्ष्य प्राप्ति क्षत्रिय धर्म स्वामिन् नापि कालोवशिष्यते भवद्भिः भेदः प्रकटितः सर्वं महाराजं वदामि दयालु अस्ति शंसति त्वाम् कोपिला भयनेन तुना नावदीनस्य सेनाभिः दुर्गभित्तिषु नायिकणाः प्रसारिताः मृत्तिकायां तत्र अयोः प्रहरयोः प्रस्फुटिष्यन्ते आषाढस्य वर्षा अपि प्रस्फोटने साहाय्यं करिष्यति प्रातः यावत् मृत्तिकाभीतौ नारीपादिपाः भविष्यन्ति तथा एव लावदीनस्य सेना प्रवेक्षति आषाढस्य अमावस्या कन्नडदेवस्य अन्तिमा रात्रिर्भविता स्वारभ्य अहं भवितास्मि जालोर्नरेशः अरे केषां राजा भविष्यति तस्य क्रूरस्य लावदीनस्य सेनया छिन्नानां नरमुण्डानां शिशूनां शवानां लज्जारक्षणार्थम् आत्मदाय प्रवृत्तानां नारीणाम् नरसंहारात्परम् उत्सवे मृच्छसेनायाः खड्गेन छिन्नानां कुत्र गच्छसि महाराज का नडदेव एतत् सर्वं किमस्ति हीरादे बीकाधय्या अस्माकं वीरसैनिकः आसीत् तस्य हननं तदपि अस्मिन् युद्धकाले एतत् किमर्थं विहितम् एषः भवतां जालौचनानां च विश्वासघाती आसीत् महाराज शत्रु अल्लादीनं प्रति कासाञ्चन मुद्राणां लोभात् एषः दुर्गस्य मृत्तिकामय गोपुरस्य रहस्यम् उद्घाटितवान् सम्प्रति शत्रु कदापि दुर्गं मध्ये प्रवेष्टुं शक्नोति अस्माकम् आशंका तु समीचीना जाता हीरादे त्वं धन्यासि त्वं स्वभर्तारमपि मृत्युना दण्डितः शृण्वन्तु दुर्गे यो योद्धुं समर्थः स सज्जां कुर्यात् सकलां सेनां ताः एव मृत्तिकामय भित्ति निक्षा एकत्रीकुर्वन्तु अद्य केसरवर्णकोष्णीशां धृत्वा साकाविधानस्य अवसरः अद्य मृत्युर्वा विजयो वा हर हर महादेव समर्पितो जनैर्नृपः स्वकर्मणि प्रवर्तताम् पवित्र शंखनाद वेद मंत्र पाठ एधताम् प्रवर्धतां बलं पराक्रमश्च देशवासिनाम् भवेत् पुनः शिरोमणिर्हि भारतं महागुरु भारतं महागुरु भारतं महागुरु। पात्र परिचय।